शिवाय ओम नमः शिवाय। पुरुखञ्जगता ॐ पञ्चनद्यः सरस्वतीमपि स्रोतसः कास्तानि खङ्गिणः ते खाग्गुसहस्रयोजने वधन्वानि तन्मसि। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। ॐ पञ्चनद्यः सरस्वतीमपि स्रोतसः कास्तानि खङ्गिणः ते खाग्गुसहस्रयोजने वधन्वानि तन्मसि। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। ॐ पञ्चनद्यः सरस्वतीमपि स्रोतसः कास्तानि खङ्गिणः ते खाग्गुसहस्रयोजने वधन्वानि तन्मसि। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। ॐ पञ्चनद्यः सरस्वतीमपि स्रोतसः कास्तानि खङ्गिणः ते खाग्गुसहस्रयोजने वधन्वानि तन्मसि। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च